हरे कृष्ण। ब्रह्मस्पृहस् श्रीब्रह्मोवाच नौमीड्यते प्रवपुषे तडिदम्बराय गुञ्जावतां सपरिपिच्छलसन्मुखाय वन्यस्रजे कवरवेत्रविशानवेणुलक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेशे महित्ववसितुं मनसान्तरेण साक्षात् तदैव किमुतात्मसुखानुभूतेः ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिताः श्रुतिकृतां तनुवान् मनोभिर्ये प्रायसो जितजितोऽप्यसि तैस्त्रिलोक्याम् श्रेयश्रुतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशल एव शिष्यते नान्यद्यथा स्थूलतुषावघातिनां पुरेह भूमन् बहवोऽपि योगिनः त्वदर्पितेहा निजकर्मलब्धया विबुध्य भक्त्यैव कथोपनीतया प्रपेदिरेञ्जोच्युतते गतिं परां तथापि भूमन् महिमा गुणस्य ते विबोधुमर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतो ह्यनन्यबोध्यात्मतया न चान्यथा गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य क ईशिरेस्य कालेन यैर्वा विमितासु कल्पैर्भूपां सवखेमिहिकाद्युभासः तत्तेऽनुकम्पां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकम् हृद्वाग्वपुर्भिर्विदधन् नमस्ते जीवे तयो मुक्तिपदे सदाय भाक् पश्येष मे नार्यमनन्त आद्ये परात्मनि त्वय्यपि मायि मायिनि मायां वितत्येक्षितुमात्मवैभवं ह्यहं कियानैच्छमिवार्चिरग्नौ अत क्षमस्वाच्युत मे रजो भुवो ह्यजानतस्त्वत्पृथगीशमानिनः अजावलेपान्धतमोन्धचक्षुषा एषोऽनुकम्पो मयि नाथवानिति क्वाहं तमो महदहं खचराग्निवार्भू संवेष्टिताण्डघटसप्तवितस्तिकायः क्वेदृग्विधा विगणिताण्डपरानुचर्या वाताध्वरोमविवरस्य च ते महित्वम् उत्क्षेपनं गर्भगतस्य पादयो किं कल्पते मातुरजोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदप्यनन्तः जगत्त्रयान्तो दधिसम्प्लवोदे नारायणस्योदरनाभिनालात् विनिर्गतो च स्त्वितिवान्न वै मृषा किन्तुईश्वरत्वान्न विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिनामात्मास्यधीशाखिललोकसाक्षी नारायणोऽङ्गं नरभूजलायनात् तच्चापि सत्यं न तदैव माया तच्चेज्जलस्थं सदसज्जगद्वपुः किं मे न दृष्टं भगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शि अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्स्नस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते यस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना अद्यैव त्वत्कृतेस्य किं मम न ते माया त्वमादर्शितम् एकोऽसि प्रथमं ततो व्रज सुहृद्वत्सा समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपासिता तावन्त्येव जगन्त्यभूस्तदमिदं ब्रह्माद्वयं शिष्यते अजानतां त्वत्पदवीमनात्मन् आत्मात्मना भासि वितत्य मायां सृष्टा विवाहं जगतो विधान इव त्वमीशोऽन्त इव त्रिनेत्रः सुरेषु ऋषिष्वीश तथैव नृष्वपि तिर्यक्षुयादस्वपि ते जनस्य जन्मासतां दुर्मदनुग्रहाय प्रभो विधातः सदनुग्रहाय च को वेत्ति भूमन् भगवन् परात्मन् योगेश्वरोऽतिर्भवतस्त्रिलोक्यां क्वा वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायां तस्मादिदं जगदशेषमसत्स्वरूपं स्वप्नाभमस्तधिषणं पुरुदुःखदुःखं त्वय्येव नित्यसुखबोधतनावनन्ते माया त उद्यदपि यत्स इवावभाति एकस्त्वमात्मा पुरुषः पुराणः सत्य स्वयं ज्योतिरनन्त आद्यः नित्योऽक्षरोऽजस्रसुखो निरञ्जनः पूर्णद्वयो मुक्त उपाधितोऽमृतः एवं विधं त्वां सकलात्मनामपि स्वात्मानमेवात्मतया विचक्षते गुरुवर्कलब्धोपनिषत्सु चक्षुषा ये ते तरन्तीव भवानृतां बुधिं
आत्मानमेवात्मतयाभिजानतां तेनैव जातं निखिलं प्रपञ्चितं ज्ञानेन भूयोऽपि च प्रलीयते रज्ज्वामहे भोगभवा भवौ यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौस्तरतज्ञभावात् अजस्रचित्तात्मनि केवले परे विचार्यमानेतरनाविवाहनि त्वामात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहोज्ञजनताज्ञता अन्तर्भवेनन्तभवन्तमेव ह्यतत्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्त्यहिमन्तरेण सन्तं गुणन्तं किमुयन्ति सन्तः अथापि ते देवपदाम्बुजद्वय प्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरं विजिन्वन् तदस्तु मे नाथ सभूरिभागो भवेत्रवान्यत्र तु वा तिरश्चां येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम् अहोदिधन्या व्रजगोरमण्यः स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मजात्मनां यत्तृप्तयेद्यापि न चालमध्वराः अहो भाग्यं नन्दगोपव्रजौकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनं येषां तु भाग्यमहिमाच्युततावदास्ताम् एकादशैव हि वयं बत भूरिभागाः एतदृशीतचषकैरसकृत् पिबामः सर्वादयोऽङ्घ्रि उदज्जा मध्वमृतासवं ते तद्भूरिभाग्यमिह जन्म किमप्यटव्यां यद्गोकुलेऽपि कथमाङ्घ्रिरजोऽभिषेकं यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजः श्रुतिमृग्यमेव येषां घोषनिवासिनाम् उत भवान् किं देवरातेति न चेतो विश्वफलात्फलं त्वदपरं कुत्राप्ययन्मुह्यति सद्वेषादिव पूतनापि सकुला त्वामेव देवा पिता यद्धामार्थसुहृत्प्रियात्मतनयप्राणाशयास्त्वत्कृते तावद्रागादयस्तेनाः तावत्कारागृहं गृहं तावन्मोहोङ्घ्रिनिगडो यावत् कृष्ण न ते जनाः प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नजनतानन्द सन्दोहं प्रतितुं प्रभो जानन्त एव जानन्तु किं बहुक्त्या न मे प्रभो मनशो वपुषो वाचो वैभवं तव गोचरः अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदेतत्तवार्पितं। हरे कृष्ण।